नमो भगवते वासुदेवाय। शुक्लांबरधरं भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वलोकानां विजये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यदोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि। धर्म प्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां सुधां वेद्यं वास्तवमस्त्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरहो रसिको भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयतयोतरवो विनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघमध्यात्मदीपमतितीर्षितां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयति गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति तं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभु निर्माय शेदे यदमूषु पूरुषकः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृषिष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अध चतुर्थोऽध्यायः। श्रीशुक उवाच अधः तमुत्पत्त्यैवाभिव्यजमानं भगवल्लक्षणं सामोऽप्यं शमवैराग्यैश्वर्यमहाविभूतिभिरनुदिनमेधमानानुभावं प्रकृतयः प्रजा ब्राह्मणा देवदाश्च वनितलसमवानायादितरां जगर्दुः तस्य क वा इत्थं विष्मणा वरीयसा बृहच्चलोकेन चौचसा बलेन श्रिया यशसा वीर्यशौर्याभ्यां च पिता ऋषभ इदीदं नाम चकार। तस्य हीन्द्र स्पर्धमानो भगवान् वर्षे न ववर्ष यदवधार्य भगवान् ऋषभदेवो योगेश्वरः प्रहस्यात्मयोगमायया स्ववर्षमजनाभं नामाभ्यवर्षत्। नाभिस्तु यदाभिलषितं सुप्रजस्त्वम् अवरुध्यादिप्रमोदभरविह्वलो गदाक्षरया गिरा स्वैरं गृहीत नरलोकसधर्मं भगवन्तं पुराणपुरुषं मायाविलसितमधिर्वत्स तातेति सानुरागमुपलाळयन् परां निर्वृतिमुपगदः विदितानुरागमापौरप्रकृति जनपदो राजा नाभिरात्मजं समयः सेतुरक्षायाम् अभिषिष्य ब्राह्मणेषूपनिधाय सह मेरुदेव्यां विशालायां प्रसन्ननिपुणेन तपसा समाधियोगेन नारायणाख्यं भगवन्तं वासुदेवमुपासीन कालेन तन्महिमानवपाप। यस्य क पाण्डवे यश्लोकावुकाहरन्ति
को नु तत्कर्म राजर्षेणाभरान्वचरेत् पुमान् अपत्यतामगदास्य हरिशुद्धेन कर्मणा ब्रह्मणोऽन्यक्कुतो नाभेर्विप्रामङ्गलपूजिताः यस्य ब्रह्मर्षि यज्ञे दर्शयामासुरोजसा अधः भगवान् ऋषभदेव स्ववर्षं कर्मक्षेत्रमनुमन्यमानः प्रदर्शित गुरुकुलवासो लब्धवरैर्गुरुभिरनुज्ञात गृहमेधिनां धर्माननुशिक्षमाणो जयन्त्यामिन्द्रदत्तायामुभयल क्षणं कर्म समाम्यायात्मानभियुज्ञानत्मात्मज जानामात्म समानानां शतं जनयामास येषां खलु महायोगी भरदो ज्येष्ठश्रेष्ठ गुण आसीद्येनेदं वर्षं भारतमिति व्यपदिशन्ति तमनुकुशावर्त इळावर्तो ब्रह्मावर्तो मलयकेतुर्भद्रसेन इन्द्रस्पृग्विद्धर्भकीकट इति नवनवतिप्रधानाः कविर्हरिरन्तरिक्ष प्रबुद्ध पिप्पलायनः आविर्होत्रोदद्रुमिळम् अञ्जसमसकरभाजनक इति भागवत धर्मदर्शना नवमहाभागवतास्तेषां सुचरितं भगवन्महिमोपबृहितं वसुदेव नारदः संवादमुपशमाय नमुपरिष्टाद्वर्णयिष्यामः यवीयांस एकाशीतिर्जायन्तेयाः पितुरादेशकरा महाशालीना महाश्रोत्रियाः यज्ञशीलाः कर्मविशुद्धा ब्राह्मणा बभूवुः भगवान् ऋषभः सज्ञ आत्मतन्त्रः स्वयं नित्यनिवृत्तानर्थपरम्परः केवलानन्दानुभव ईश्वर एव विपरीतवत् कर्माण्यारभमाणः कालेनानुगतं धर्ममाचरणेनोपशिक्षयन्नन्तत्विदां सम उपशान्तो मैत्रः कारुणिको धर्मार्थयश प्रजानन्दामृतावरोधेन गृहेषु लोकं नियमयत् यद्यचीर्षण्याचरितं तत्तदनुवर्तते लोकः यद्यपि स्वविदितं सकलधर्मं ब्राह्मं गुह्यम् ब्राह्मणैर्दर्शिता मार्गेण सामादिभिरुपायर्जिनदामायुषाशास द्रव्यदेशकालवयः श्रद्धर्त्विग्विविधो देशोपचितैः सर्वैरपि क्रतुभिर्यदोपदेशं शतकृत्वजया इयाज भगवद्दर्शनेन परिरक्ष्यमाण एतस्मिन् वर्षे न कश्चन पुरुषो वाञ्छत्यभिद्यमान निमिवात्मनोऽन्यस्मात् कथञ्चन किमपि कर्हिचिदविवेक्षते भर्तर्यनुशसवनं विजृम्भितस्नेहातिशयन्तम् अन्तरेण स कदाचिदडमानो भगवान् ऋषभो ब्रह्मावर्तगदो ब्रह्मर्षि प्रवरसभायां प्रजानां निशामयन्तीनामात्मजानवहिदात्मनः प्रश्रय प्रणयवरसुयन्त्रितानप्युपशिक्षयन्निति होवाच इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे चतुर्थोऽध्यायः। ओम नमो भगवते वासुदेवाय। थैंक यू।